पहले कार्यक्रम संक्षिप्त रूपेण वर्तते। ओम यस्तत्त्वारूपमाद्यं प्रभवति जगतो लेखधानुग्रहाय प्रक्षीणाक्लेशराशेः विषयविशदरा शतभूविच्छिन्नभोगी सर्वज्ञानप्रसूदे भुजगपरिकरापीडये यस्य नित्यं भारत सर्वकारेण प्रवर्तितम् अयम् सद्भावना समारोहः सम्पूर्णे देशे आयोज्यते। अस्मिन्नेव क्रमे अस्माकं विद्यापीठे अयं कार्यक्रमः प्रारभ्यते। अस्मिन्नेव कार्यक्रमे अस्माकं प्रोफेसर नागेन्द्र झा महोदयः पुराणशास्त्ररूपेण तथा भवन्तः जानन्ति एव ते अध्यक्षपदम् अद्यः तत्र स्वीकुर्वन्ति इति मन्ये। तदधुनां स्वागतम् मुख्य अतिथिरूपेण अस्माकं संरक्षकाः कुलपतिमहोदय प्रोफेसर् रमेश कुमार पाण्डे महोदय वर्तन्ते। तेषां स्वागतमपि कर्तधुनां कुर्वन्ति। एवञ्च वेद वेदांत संकाय प्रमुख महोदय प्रोफेसर हरिहर त्रिवेदी महोदय वर्तन्ते। तेषामपि स्वागतं कर्तव्यं। पश्चात् ज्ञान विज्ञान संकाय प्रमुखः प्रोफेसर रमेश कुमार पाठक महोदय रमेश प्रसाद पाठक महोदय वर्तन्ते। तेषामपि स्वागतं कर्तव्यं। यथा भवन्तो जानन्ति एव सद्भावना दिवसः अत्र प्रारभ्यते। सद्भावना सर्वेषां कृते सद्भावना कथं स्यात् इति सर्वकारेण तत्र मन्तव्यम्। अस्माकं बुद्धिः द्विविधा वर्तते, सद्बुद्धिः असद्बुद्धिश्च। यदा सद्बुद्धिः भवति, सत्त्वनिष्ठात्मिका बुद्धिर्भवति, तदा सद्भावना जायते। यदा तामसयुक्तात्मिका बुद्धिर्भवति, तदा असद्भावना जायते। अतैव अस्माकं प्रयासः एव करणीयः, अस्माकं बुद्धिः नित्यमेव सत्रूपेण जायते इति चिन्तनं मननं कृत्वा एव कार्यम् अस्माभिः करणीयः। अत्र सङ्कल्पितोऽयं दिवसः। अस्मिन् क्रमे सर्वप्रथमं संक्षिप्तकार्यक्रमोऽयं वर्तते। सर्वप्रथमं वैदिकमङ्गलाचरणं तत्र विधास्यन्ति विद्यापीठीय छात्र रविकुमार शर्मा एवं तेषां सहयोगिनः रविकुमार शर्मा त्वरितमेव आगच्छन्तु। त्वरितं अतिथीनां सर्वेषाम् आगतानां
सभ्यागतानां स्वागतं विधास्यन्ति अस्माकं माननीयः प्रोफेसर हरिहर त्रिवेदी महोदय स्वागतं सर्वेषां स्वागतं हरि ओम विश्वानि देवा समितत्तु नेतानि परागुमो जत्पतरन्तन्नासुमो अज्ञानतिमिरान्धस्य ज्ञानञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्रीगुरवे परम श्रद्धेयाः सम्माननीयाः कुलपति महोदयाः अस्माकं शिक्षा जगतः अधिष्ठात्री रूपेण अत्र विराजमानाः प्रोफेसर श्री नागेन्द्र झा महोदयाः विद्यापीठस्य सर्वांगीण विकासाय सम्बद्धाः कुलसचिव महोदयाः तथा च अस्माकं शिक्षा विभागस्य संकाय प्रमुखाः श्री पाठक महोदयाः अस्य कार्यक्रमस्य सद्भावना दिवसस्य संचालकाः प्रोफेसर श्री सिरोहि महोदयाः विद्यापीठस्य वित्ताधिकारिणः तत्तत् संकाय प्रमुखाः तत्तत् विषयस्य निष्णाताः विभागाध्यक्षाः विद्वांसः विदुष्यश्च समुपस्थिताः विद्यापीठस्य सर्वे छात्राः छात्र्यश्च अद्य महदानन्दस्य दिवसः अस्ति यदद्य कुलपति महोदयानां सान्निध्ये सद्भावनादिवसस्य शपथग्रहणं वयं सर्वे करिष्यन्ति सद्भावना सर्वेषु भवितव्या सद्भावनैव सर्वं कार्यं भवितुमर्हति सर्वं कार्यं भवितुमर्हति यदा सर्वेषु जनेषु सद्भावना भवति तदा सर्वं कार्यं निर्विघ्नतया सम्पूर्णं भवत्येव नास्ति सन्देहः विशेषरूपेण अत्र छात्राः समुपस्थिताः सन्ति छात्राणां कृते शास्त्रेषु उक्तं विद्या ददाति विनयं विनयाद्यादि पात्रतां पात्रत्वात् धर्माप्नोति धनात् धर्मं तत् सुखं विनयत्वं छात्रेषु भवितव्यम् अनेनैव छात्राः विद्यां गृह्णन्ति याज्ञवल्क्यमहर्षिणा याज्ञवल्क्यशिक्षायाम् उक्तं गुरुशुश्रूषया विद्या पुष्कलेन धनेन वा अथवा विद्यया विद्या चतुर्थं नोपलभ्यते अतएव गुरुशुश्रूषा कर्तव्या गुरूणाम् आज्ञा परिपालनीया सर्वदैव अध्ययनं विधेयं काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा अतएव अहम् एतदेव निवेदयामि सर्वे छात्राः श्रमपूर्वकम् अत्र अध्ययनं कुर्वन्तु मनसि सद्भावना भवेत् एतदर्थम् अयं कार्यक्रमः समायोजितः ततः परं पुनः पुनः अहं सर्वेषां स्वागतं व्याहरामि एकेन श्लोकेन अहं सर्वेषां स्वागतं कृत्वा वाणीं पूर्णं करिष्यामि पयसा गमनं कमलेन पयः पयसा कमलेन विभाति सरः मणिना वलयं वलयेन मणिः मणिना वलयेन विभाति करः शशिना च निशा निशया च शशि शशिना निशया च विभाति नभः भवता च सभा सभया च भवान् भवता सभया च
विभावयम् पुनः पुनः सर्वेषां स्वागतं व्याहरणम् धन्यवादः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखः भवेत् इति वचनं निसृति यदा सद्भावना भवति मनसि तदैव एतादृशवचनं तत्र निसृति मुखादि अग्रे मुख्य अतिथिरूपेण अस्माकं कृते महोदयः प्रोफेसर् रमेशकुमार् पाण्डे महोदयः वर्तन्ते अत्र शपथग्रहणसमारोहोऽपि वर्तते सङ्कल्पितोऽयं दिवसः अत्र निवेदयामि प्रोफेसर् पाण्डे महोदय अत्र आगत्य स्वकीय स्वकीयेन भाषेण अस्मान् उद्बोधयन्तु करकमलस्थां स्फाटिति लक्षमालां नखकिरणविभिन्नां दाडिमीबुद्ध्या प्रतिफलमनुकर्षन् येन कीरो निषिद्धः सम्मुखे पाणिते मन्दः सः पाणिते मन्दः सः परं श्रद्धेयः अस्माकं विद्यापीठस्य विभिन्न संकायानां संकायाध्यक्षाः कार्यक्रमस्यास्य अध्यक्षाः आचार्यकुलस्य सदस्याः कुलसचिवाः वित्ताधिकारी महोदयाः अन्ये सर्वे छात्राः अत्र वयं सर्वे सद्भावनादिवसम् उपलक्ष्य अत्र समवेताः पश्यन्तु भवन्तः सर्वे कीदृशी विडम्बना अस्माकं भारतीयानां यः देशः समग्रे विश्वे शान्तेः सद्भावनायाः सन्देशं बहुकालात् ददाति तस्मिन् देशेपि सद्भावनादिवसस्य परिपालनस्य आवश्यकता वयं भारतीयाः प्रथमं वेदेषु वेदाध्ययने जानन्ति भवन्तः यदा आचार्यः अथ च शिष्यः मिलित्वा वेदाध्ययनं कुर्वन्ति तदानीं किं प्रार्थनां कुर्वन्ति सह नावतु सह नौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषा वहै अर्थात् हे भगवन् आवयोः अर्थात् गुरुशिष्ययोः रक्षणं भवन्तः सम्पादयन्तु आवयोः पालनं भवन्तः सम्पादयन्तु आवयोः अध्ययनं तेजस्वी भवतु आवयोर्मध्ये कदापि काचित् विद्वेषभावना न भवेत् एतादृशी प्रार्थना मिलित्वैव सम्पादयन्ति आचार्याः च शिष्याः अस्माकं सम्पूर्णः देशः वर्गद्वये विभक्तमस्ति एकः आचार्यवर्गः अपरश्च शिष्यवर्गः प्राचीनकाले जो जः राजा सोऽपि शिष्यः कस्यचित् गुरोः सर्वेऽपि अधिकारिणः ते सर्वेऽपि शिष्यः कस्यचित् गुरोः अतीव सम्पूर्णः समाजः गुरुशिष्यरूपेण विभक्तः आसीत् पश्यन्तु सर्वे मिलित्वा यदा एवं वदन्ति परस्परं प्रार्थनां कुर्वन्ति परस्पर उन्नयने कार्यं कुर्वन्ति एतत् कथं सम्भवति सद्भावनीयमेव सम्भवति अथ च ऋग्वेदे तत् संज्ञानसूक्ते अस्ति सङ्गच्छध्वं संवदध्वं सम्भो मनांसि जानतां देवाभागं यथा पूर्वे सञ्जानाना उपासते अनेन मन्त्रेण किं सिद्ध्यति यथा पूर्वे प्राचीनकाले देवाः सद्भावनीयैव एकीभूताः विविधेषु यागेषु समवेताः भवन्ति स्म तथैव वयं सर्वे सङ्गच्छध्वं संवदध्वं सम्भो मनांसि जानतां सहैव कार्यं कुर्मः सहैव गच्छामः सहैव वर्तेम तर्हि इयं सद्भावना न केवलं नवीना प्राचीनकालादेव अस्मिन् देशे तथापि अत्रत्याः ये जनाः आधुनिकीं परिस्थितिं परिलक्ष्य सद्भावनादिवसं कल्पयन्ति भवतु
सद्भावनैव वस्तुतः समाजे उन्नतिर्जायते परस्पर मैत्री भावनैव कार्य सिद्धि भवति सर्वेषां उन्नयनेन अयं निजः परोपेति गणना लघु चेतसाम् उदार चरितानां वसुधैव कुटुम्बकम् एतादृशी भावना कुतः आगता अस्माकं देशादेव एतादृशः अस्माकं भारतवर्षः अस्मिन् देशे पाश्चात्य संस्कृतेः प्रभावात् कश्चन एतादृशः युगः इदानीं प्रवर्तते यत्र सद्भावना न दृश्यते अतएव पुनः सद्भावनायाः प्रतिष्ठानार्थम् अयं दिवसः कल्पितः अस्ति मन्त्रालयेन निर्दिष्टः अथ च विश्वविद्यालय अनुदान आयोगेन निर्दिष्टः सर्वत्र सर्वेषु संस्थानेषु सर्वेषु विद्यालयेषु सद्भावना दिवसः भवतु इति बुद्ध्या वयं सर्वे सम्भूय सम्भावना दिवसं परिपालयामः यतो हि भवन्तः सर्वे अध्यापकाः छात्राः उपस्थिताः सन्ति अतएव एकम् अपरमपि निवेदनम् अस्ति अस्माकं संस्कृतसप्ताहस्य शुभारम्भः भवति षड्विंशदिनाङ्कात् आरभ्य सितम्बर मासस्य प्रथमदिनाङ्कं यावत् संस्कृतसप्ताहः वर्तते वस्तुतः अस्माकं छात्राणाम् अध्यापकानां कृते सम्पूर्णं जीवनं संस्कृतमयम् अस्ति सम्पूर्णं वर्षं संस्कृतवर्षम् अस्ति तथापि किमपि उद्देश्य कृतम् अस्ति तद् उद्देश्यं किमस्ति संस्कृतस्य तावत् सर्वत्र प्रचारः प्रसारश्च ये सामान्याः जनाः सन्ति तेषामपि संस्कृते रुचिम् उत्पादनार्थं केचन प्रयत्नः अवश्यमेव करणीयाः इति मनसि निधाय एतादृशः कश्चन सङ्कल्पः मानवसंसाधनविकासमन्त्रालयेन अर्थात् भारतसर्वकारेण नीतः विगतेभ्यः कतिपयवर्षेभ्यः अयं कार्यक्रमः प्रचलति अस्मिन् कार्यकाले किं करणीयमस्ति बहुविधाः कार्यक्रमाः सन्ति तत्र प्रतियोगिताः सन्ति भाषणानि अपि सन्ति कविसम्मेलनमपि अपि वर्तते एतत् सर्वं भविष्यति किन्तु एकः सङ्कल्पः अस्माभिः सर्वैः करणीयः वर्तते सर्वेपि अध्यापकाः सर्वे च छात्राः तेषु दिवसेषु संस्कृतसप्ताहान्तर्गत दिवसेषु संस्कृतमाध्यमेनैव व्यवहारं कुर्वन्तु सर्वत्र कक्षायाम् अथ च बहिः विद्यालये परिसरे वा गमनागमने बसे वा गृहे वा सर्वत्र संस्कृतमाध्यमेन यदि व्यवहारं कुर्वन्ति तर्हि ते किं भविष्यति संस्कृतवाणी संस्कृतवाण्याः देवता सरस्वती अवश्यमेव प्रसन्ना भविष्यति तस्याः प्रसादात् सर्वं सिद्धं भवति अस्माकम् आचार्याणाम् अस्माकं छात्राणां च भवतां च व्यवहारकुशलता व्याहारकुशलता च अपि सम्भाषणेपि भवतां कौशलम् अवश्यमेव अधिकं भविष्यति अनेन खलु सङ्कल्पेन अतएव अयमपि सङ्कल्पः अस्माभिः सर्वैः स्वीकर्तव्यः स्वीकरणीयः एव भवति अस्मिन् सद्भावनादिवसे एकः सङ्कल्पः अस्ति यद्यपि सः सङ्कल्पः हिन्दीभाषायां लिखितमस्ति तर्हि हिन्दीभाषामाध्यमेन सङ्कल्पं वयं कुर्मः अथवा संस्कृतभाषामाध्यमेन केन कया भाषया संस्कृतभाषया अस्माभिः सङ्कल्पं तावत् सङ्कल्पः करणीयः भवतु अहम् अग्रे वदामि हिन्दीभाषायां लिखितमस्ति अनूद्य संस्कृतमाध्यमेन कथयामि अतएव अहम् अग्रे वदामि भवन्तः अस्माकं पश्चात् भवन्तः अनुवदन्तु अहं प्रति जाने कामपि जातिं कमपि धर्मं कमपि क्षेत्रं कमपि लिङ्गं कामपि भाषां वा अपरिगणय्य सर्वेषां जनानां भावनात्मक एकतां सद्भावं च संवर्धयितुं कार्यं करिष्यामि अहम् एतदपि प्रति जाने हिंसां विनैव वार्तालापमाध्यमेन संवैधानिकसाधनानां माध्यमेन अस्मासु मध्ये प्रचलितां कामपि विमतिं समाधातुं प्रयत्नं करिष्यामि इति। Thank you.
कथम तुरंत में तत्र हिंदी भाषाया रूपांतरम तत्र संस्कृत भाषाया कृतम भवति इति धन्यवादः। भवद्भिः उक्तं तत्र षड्विंशति दिनांकात् एव अस्माकं संस्कृत समारोह आयोज्यते। तस्मिन् समारोहे अनेकाः कार्यक्रमाः अत्र संकल्पिताः वर्तन्ते। तेषां सूचना तुरंतमेव तत्र सूचनापट्टे तत्र अंकिता भविष्यति। एवं च तत्र पश्यन्तु तस्मिन् कार्यक्रमे एव सचिव भवन्तु सर्वे। एक अपरा की सूचना वर्तते। अस्मिन् सप्ताहे संस्कृत सप्ताहे विविधेषु संस्कृत संस्थानेषु बहवः अध्यापकाः आचार्याः अथ च शोधच्छात्राः तत्र गत्वा संस्कृतं प्रति रुचिं उत्पादयितुं प्रयत्नं करिष्यन्ति। एतदर्थं तावत् प्रशिक्षिताः शोधच्छात्राः तत्र प्रेषयिष्यन्ते। एतदर्थं शोधच्छात्राणां प्रशिक्षणार्थम् एकः कश्चन कार्यक्रमः त्रयोविंशतिदिनाङ्के रविवासरे अस्माकं विद्यापीठे आयोजितः वर्तते। यत्र दिल्ली विश्वविद्यालयस्य जवाहरलाल नेहरू विश्वविद्यालयस्य अथ च अस्माकं विद्यापीठस्य शोधच्छात्राः समभूय प्रशिक्षणं प्राप्स्यन्ति। भवन्तः ये शोधच्छात्राः तत्र गन्तुम् अथ च किमपि प्रशिक्षणं प्राप्तुं वाञ्छन्ति ते स्वनामाङ्कनं कुर्वन्तु येन भवतां सर्वेषाम् अत्र प्रशिक्षणं भवेत् इति। धन्यवादः। तदनन्तरम् अस्माकं वित्ताधिकारिणी महोदय यद्यपि संक्षिप्त कार्यक्रमः वर्तते तत्र निवेदनम् अस्ति संक्षिप्तेन उद्बोधनेन तत्र उद्बोधयति संक्षिप्त अध्यक्षीय भाषणम् इदानीं अध्यक्षमहोदय अत्र अवशिष्टाः सन्ति आदरणीय कुलपति महोदय, आदरणीय कुल सचिव महोदय, मुख्य अतिथि, अध्यक्ष महोदय, सभी आचार्यगण, अधिकारियों, कर्मचारीगण और प्यारे दोस्त, जैसा आप सभी जानते हैं आज हम सब सद्भावना दिवस मना रहे हैं। राजीव गांधी जी की जन्मतिथि पर ये दिवस मनाया जाता है। आज उनकी 71वां जन्म दिवस है और उसी के अवसर पर भारत सरकार की तरफ से ये पूरा जो दिन है उसको नेशनल इंटीग्रेशन के तहत सद्भावना दिवस के रूप में मनाया जाता है। मुझे राजीव गांधी जी की कुछ पंक्तियां अभी याद आ रही हैं जो बड़ी प्रासंगिक हैं युवा लोगों के लिए। भारत एक प्राचीन देश है पर एक युवा राष्ट्र है। हम सब युवा हैं और युवा राष्ट्र होने के नाते मैं ऐसा देश देखना चाहता हूँ जो स्वतंत्र हो, स्वावलंबी हो और मानवता के क्षेत्र में विश्व के जितने राष्ट्र हैं उन सब में सबसे आगे पंक्ति में खड़ा हो। तो मानवता की सेवा की जब हम बात करते हैं तो सद्भावना तो अपने आप आ जाती है, पर बड़ा क्लिष्ट सा शब्द है सद्भावना। यानी कि कैसी भावना? अच्छी भावना। अब अच्छी भावना तो ये भी हो सकती है कि क्लास अटेंड ना करें, पिक्चर देखने चले जाएं, ये भी हो सकती है कि व्हाट्सएप चेक कर लें, थोड़ा लेक्चर बाद में सुन लेंगे। नहीं, ये सद्भावना नहीं है। सद्भावना, मैं उस भावना की बात कर रही हूँ जिसका बहुत आपके व्यक्तिगत जीवन से जो रिलेटेड है, और जो व्यक्तिगत जीवन बहुत सुंदर होता है तो समाज सुंदर होता है, राष्ट्र सुंदर होता है और मानवता की सेवा तो खुद ही हो जाती है। तो सद्भावना क्या है? वो भावना जो आपके अंतर्मन से निकले, जो अंतरात्मा की भावना, वो भावना जो आप चाहें दूसरे आपके लिए रखे, वही सद्भावना है। तो क्या आप चाहेंगे कि जब आप क्लास ले रहे हो और आपके विद्यार्थी पिक्चर देखने चले जाएं? नहीं। तो बहुत बहुत आसान सा एक तरीका है चेक करने का कि ये भावना सद्भावना है या नहीं,
और जब उस सद्भावना से हम वो व्यवहार करते हैं जो हम अपने लिए भी चाहते हैं, तो सबकी सेवा, समाज की, परिवार की और राष्ट्र की और फिर सारी मानवता की सेवा खुद ही हो जाती है। तो आज हम ये मन में लेके चलें, पूरे दिन ये भावना साथ में रखें कि आज तो बिल्कुल सद्भाव में ही रहना है, तो फिर सद्भावना दिवस तो मन ही जाएगा। धन्यवाद। अध्यक्षे भाषण विधाषन्ति कुलानुशासक महोदयः प्रोफेसर नागेन्द्र झा। दिव्यमव्ययं धाम शारस्वतमुपास्महे यत्प्रसादात् प्रलीयन्ते मोहान्धतमसच्छकाः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् वन्दे गुरुपरम्पराम्। ॐ शान्तिश्शान्तिश्शान्तिः। आदरणीय परम सम्मान्य अस्य विद्यापीठस्य कुलपति महोदयाः, कुलसचिवाः, विशिष्ट अतिथयः, श्रीमन्तः वेदांग संकाय अध्यक्षः हरिहर त्रिवेदी महोदयाः, आधुनिक ज्ञान विज्ञान संकाय अध्यक्षः परम आदरणीयः पाठक महोदयाः, वित्ताधिकारिणी महोदयाः, अन्य च विद्यापीठस्य आचार्य कुल सदस्याः, छात्राः, छात्रियश्च, यदा कदा अयम् दिवसः अस्माभिः परिपाल्यते, अयम् दिवसः एतादृशः दिवसः प्रायः आमोदस्य कृते भवति, स्वसदृशानाम् अध्यापकानां कृते अयम् अवसरः प्रमोदस्य भवति। एषा अस्माकं पुरातनी परंपरा अस्ति, सद्भावनायाः केवलं अद्यैव परिपाल्यते इति नास्ति, केषाञ्चन जन्म अस्ति, मृत्युः अस्ति, तदा एव सद्भावना अस्माभिः परिपाल्यते, एतत् नास्ति। अस्माकं परम्परायां यस्मिन् देशे च आचारः पारम्पर्यक्रमागतः वर्णानां सान्तराणां सहस्राचार उच्यते, सद्भावना यदि या यस्य नाम अस्माभिः दत्तमस्ति तत्र निश्चितत्वेन परम्परायाः चर्चा भवत् जाता आसीत्। का परम्परा अस्माकम्? ऋषिकुलीया परम्परा अस्माकम्। ऋषिकुले किं भवति स्म? सत् असत् भावना इति सद्भावना, सत् असत् द्विविधात्मिका क्रिया तत्र दत्तमस्ति, तत्र असत् परित्यक्तम् अस्ति, सत् अस्ति, सत् सताम् आचारः, सदाचारः, सत् भावना इति सद्भावना। तत्र एका सूक्ति तत्र उट्टङ्किता अस्ति, परस्परं भावयन्तः श्रेयः परमवाप्स्यथ, क्या परस्परं भावयन्तः श्रेयः परमवाप्स्यथ, यानी तत्र यदि अस्ति परस्परं व्यवहारः अस्माकं यद्भवति, यादृशव्यवहारः भवति सा एव सद्भावना अस्ति। सद्भावना कुतः समायाता? सा सद्भावना ऋषिपरम्परातः प्राप्ता अस्ति। परम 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 इति परंपरा, परम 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 इति परंपरा, यानी ततः ततः एव पूर्वजादेव अस्माभिः सा परंपरा प्राप्ता, यद् वयं सत्यं सत्यं वदिष्यामः, असत्यं न वदिष्यामः। क्या है? स्तेयं हिंसा नृपोदम्भः काम क्रोध